रामदूताय पवननन्दनाय केसरीसुताय श्रीरामसखाय धनं प्रदाय च नमोऽस्तुते। ॐ नमो अञ्जनीसुताय महाबलाय स्कन्दोऽस्यानं कपिश्रेष्ठ रामदूताय च नमामि तम्। ॐ हनुमते रामदूताय पवननन्दनाय केसरीसुताय श्रीरामसखाय धनं प्रदाय च नमोऽस्तुते। ॐ नमो अञ्जनीसुताय महाबलाय स्कन्दोऽस्यानं कपिश्रेष्ठ रामदूताय च नमामि तम्। ॐ हनुमते रामदूताय पवननन्दनाय केसरीसुताय श्रीरामसखाय धनं प्रदाय च नमोऽस्तुते। ॐ नमो अञ्जनीसुताय महाबलाय स्कन्दोऽस्यानं कपिश्रेष्ठ रामदूताय च नमामि तम्। ॐ हनुमते रामदूताय पवननन्दनाय केसरीसुताय श्रीरामसखाय धनं प्रदाय च नमोऽस्तुते। ॐ नमो अञ्जनीसुताय महाबलाय स्कन्दोऽस्यानं कपिश्रेष्ठ रामदूताय च नमामि तम्। ॐ हनुमते रामदूताय पवननन्दनाय केसरीसुताय श्रीरामसखाय धनं प्रदाय च नमोऽस्तुते। ॐ नमो अञ्जनीसुताय महाबलाय स्कन्दोऽस्यानं कपिश्रेष्ठ रामदूताय च नमामि तम्। ॐ हनुमते रामदूताय पवननन्दनाय केसरीसुताय श्रीरामसखाय धनं प्रदाय च नमोऽस्तुते। ॐ नमो अञ्जनीसुताय महाबलाय स्कन्दोऽस्यानं कपिश्रेष्ठ रामदूताय च नमामि तम्। ॐ हनुमते रामदूताय पवननन्दनाय केसरीसुताय श्रीरामसखाय धनं प्रदाय च नमोऽस्तुते। ॐ नमो अञ्जनीसुताय महाबलाय स्कन्दोऽस्यानं कपिश्रेष्ठ रामदूताय च नमामि तम्। ॐ हनुमते रामदूताय पवननन्दनाय केसरीसुताय श्रीरामसखाय धनं प्रदाय च नमोऽस्तुते। ॐ नमो अञ्जनीसुताय महाबलाय स्कन्दोऽस्यानं कपिश्रेष्ठ रामदूताय च नमामि तम्। ॐ हनुमते रामदूताय पवननन्दनाय केसरीसुताय श्रीरामसखाय धनं
प्रदाय च नमोऽस्तुते। ॐ नमो अंजनीसुताय महाबलाय स्कंदोऽस्यानं कपिश्रेष्ठ रामदूताय च नमामि तम्। ॐ हनुमते रामदूताय पवननंदनाय केसरीसुताय श्रीरामसखाय धनं प्रदाय च नमोऽस्तुते। ॐ नमो अंजनीसुताय महाबलाय स्कंदोऽस्यानं कपिश्रेष्ठ रामदूताय च नमामि तम्। ॐ हनुमते रामदूताय पवननंदनाय केसरीसुताय श्रीरामसखाय धनं प्रदाय च नमोऽस्तुते। ॐ नमो अंजनीसुताय महाबलाय स्कंदोऽस्यानं कपिश्रेष्ठ रामदूताय च नमामि